निश्चयस्यास्ति वक्षसि वृन्दावन विहारन्तम् श्रीकृष्णम् हृदि चिन्तये लिखामि सजानन्द स्वामी सर्वान् निजाश्रितान् नानादेशस्थितान् शिक्षापत्रिम् वृत्तालयस्थितः भ्रात्रो रामप्रतापेच्छ रामयोर्धर्मजन्मनोः यावयोध्या प्रसादाख्य रघुवीराभिधौ सुतौ मुकुन्दानन्दमुख्याश्च नैष्टिका ब्रह्मचारिणः गृहस्थाश्च मया रामभट्टाध्याये मदाश्रयाः सधवा विधवायोषा याश्च मच्छिष्यताम् गताः मुक्तानन्दादयो ये स्युः साधवश्चाखिलायपि स्वधर्मरक्षिकामेतैः सर्वे वाच्या सदाशिषः श्रीमन्नारायण स्मृत्या सहिताः शास्त्रसम्मताः एकाग्रेणैव मनसा पत्रीलेखः सहेतुकः अवधार्योऽयमखिलैः सर्वजीवहितावहः ये पालयन्ति मनुजाः सच्छास्त्रप्रतिपादितान् सदाचारान् सदा तेऽत्र परत्र च महासुखाः तानुलङ्घ्यात्र वर्तन्ते ये तु स्वैरम् कुबुद्धयः त इहामुत्र च महत् लभन्ते कष्टमेव हि अतो भवद्भिर्मच्छिष्यैः सावधानतयाखिलैः प्रीत्यैतामनुसृत्यैव वर्तितव्यम् निरन्तरम् कस्यापि प्राणिनो हिंसा नैव कार्यात्र मामकैः सूक्ष्मयूकामत्पुणादेरपि बुद्ध्या कदाचन देवतापितृयागार्थमप्यजादेश्च हिंसनम् न कर्तव्यमहिंसैव धर्मः प्रोक्तोऽस्ति यन्महान् स्त्रिया धनस्य वा प्राप्त्यै साम्राज्यस्य च वा क्वचित् मनुष्यस्य तु कस्यापि हिंसा कार्या न सर्वथा आत्मघातस्तु तीर्थेऽपि न कर्तव्यश्च न क्रुधा अयोग्याचरणात् क्वापि न विशोद्बन्धनादिना न भक्ष्यम् सर्वथा मांसम् यज्ञशिष्टमपि क्वचित् न पेयम् च सुरामद्यमपि देवनिवेदितम् अकार्याचरणे क्वापि जाते स्वस्य परस्य वा अङ्गच्छेदो न कर्तव्यः शस्त्राद्यैश्च क्रुधापि वा स्तेन कर्म न कर्तव्यम् धर्मार्थमपि केनचित् सस्वामिकाष्ठपुष्पादिनग्राह्यम् तदनग्नया व्यभिचारो न कर्तव्यः पुंभिः स्त्रीभिः समाश्रितैः द्युतादिव्यसनम् त्याज्यम् नाद्यम् भङ्गादिमादकम् अग्राह्यानेन पक्वम् यदन्नम् तदुदकम् च न जगन्नाथपुरोऽन्यत्र ग्राह्यम् कृष्णप्रसाद्यपि मिथ्यापवादः कस्मिंश्चिदपि स्वार्थस्य सिद्धये नारोप्यो नापशब्दाश्च भाषणीया कदाचन देवतातीर्थविप्राणाम् साध्वीनाम् च सतामपि वेदानाम् च न कर्तव्या निन्दा श्रव्या न च क्वचित् देवतायै भवेद्यस्यै सुरामांस निवेदनम् यत्पुरोजादिहिंसा च न भक्ष्यम् तन्निवेदितम् दृष्ट्वा शिवालयादीनि देवागाराणि वर्त्मनि प्रणम्यतानि तद्दैव दर्शनम् कार्यमादरात् स्ववर्णाश्रमधर्मो यः सहातव्यो न केनचित् परधर्मो न चाचर्यो न च पाखण्डकल्पितः कृष्णभक्ते स्वधर्माद्वा पतनम् यस्य वाक्यतः स्यात्तन्मुखान्न वैश्रव्या कथा वार्ताश्च वा प्रभोः स्वपरद्रोह जननम् सत्यम् भाष्यम् न कर्भिजित कृतघ्नसङ्घस्तक्तव्यो लुञ्चाग्राह्या न कस्यचित् चोरपापे व्यसनिनाम् सङ्गः पाखण्डिनाम् तथा कामिनाम् च न कर्तव्यो जनवञ्चनकर्मणाम् भक्तिम् वा ज्ञानमालम्य स्त्रीद्रव्यरसलोलुभाः पापे प्रवर्तमानाः स्युः कार्यस्तेषाम् न सङ्गमः कृष्णावताराणाम् खण्डनम् यत्र युक्तिभिः कृतम् स्यात् तानि शास्त्राणि न मान्यानि कदाचन
अगालितं न पातव्यं पानीयं च पयस्तथा स्नानादिनैव कर्तव्यं सूक्ष्मजन्तुमयम्भसा यदौषधं च सुरया सम्पृक्तं पललेन वा अज्ञातवृत्तवैद्येन दत्तं चाद्यं न तत्परितं स्थानेषु लोकशास्त्राभ्यां निषिद्धेषु कदाचन मलमूत्रोत्सर्जनं च न कार्यं स्त्रीवनं तथा अद्वारेण न निर्गम्यं प्रवेष्टव्यं न तेन स्थाने सस्वामिकेवासक्कार्यो पृष्ट्वा न तत्पतिम् ज्ञानवार्ता श्रुतिर्नार्या मुखात् कार्या न पुरुषैः न विवादस्त्रिया कार्या नराज्ञा न तज्जनैः अपमानो न कर्तव्यो गुरूणां च वरीयसाम् लोके प्रतिष्ठितानां च विदुषां शस्त्रधारिणाम् कार्यं न सहसा किञ्चित् कार्यो धर्मस्तु सत्वरम् पाठनीयाधीतविद्या कार्यः सङ्गोऽन्वहं सताम् गुरुदेवनुपेक्षार्थं न गम्यं रिक्तपाणिभिः विश्वासघातो न कार्यः स्वश्लाघास्वमुखेन च यस्मिन् परिहितेऽपि स्युर्दश्यान्यङ्गानि चात्मनः तदुष्यं वसनं नैव परिधार्यं मदाश्रितैः धर्मेण रहिता कृष्णभक्तिः कार्यान सर्वथा अग्ननिन्दाभयानैव त्याज्यं श्रीकृष्णसेवनम् उत्सवाहेषु नित्यं च कृष्णमन्दिरमागतैः पुंभिस्पृश्यान वनितास्तत्र ताभिश्च पूरुषाः कृष्णदीक्षां गुरौ प्राप्तैस्तुलसीमालिके गले धार्ये नित्यं चोद्वपुण्ड्रं ललाटादौ द्विजातिभिः तत्तु गोपीचन्दनेन चन्दनेनाथवा हरेः कार्यं पूजावशिष्टेन केशरादियुतेन च तन्मध्येव कर्तव्यः पुण्ड्रद्रव्येण चन्द्रकः कुङ्कुमेनाथवा वृत्तो राधा लक्ष्मीप्रसादिना सच्छुद्रा कृष्णभक्तायै तैस्तु मालोर्ध्वपुण्ड्रके द्विजातिवद्धारणीये निजधर्मेषु संस्कृतैः भक्तैस्तदितरेर्माले चन्दनादिन्धनोद्भवे धार्ये कण्ठे ललाटेऽथं कार्यं केवलचन्द्रकः त्रिपुण्ड्ररुद्राक्षधृतिर्येषां स्यात् स्वकुलागता तैस्तु विप्रादिभिः क्वापि न त्याज्या सा मदाश्रितैः एकात्म्यमेव विज्ञेयं नारायणमहेशयोः उभयोर्ब्रह्मरूपेण वेदेषु प्रतिपादनात् शास्त्रोक्तयापद्धर्मो यः सत्त्वल्पापदिकर्हित मदाश्रितैर्मुख्यतया गृहीतव्यो न मानवैः प्रत्यहं तु प्रबोद्धव्यं पूर्वमेवोदयाद्रवेः विधाय कृष्णस्मरणं कार्यः शौचविधिस्ततः उपविश्यैव तेऽकत्र कर्तव्यं दन्तधावनम् स्नात्वा शुच्यम्बुना धौते परिधार्येत वाससि उपविश्य ततः शुद्धासने शुचिभूतले असङ्कीर्ण उपस्पृश्यम् प्राङ्मुखम् वोत्तरामुखम् कर्तव्यमूर्ध्वपुण्ड्रम् च कुम्भिरेव स चन्द्रकम् कार्यः सधवनारीभिर्भाले कुङ्कुमचन्द्रकः पुण्ड्रम् वा चन्द्रको भाले न कार्योऽमृतनाथया मनसा पूजनम् कार्यम् ततः कृष्णस्य चाखिलैः प्रणम्य राधा कृष्णस्य लेख्यार्चाम् ततयादरात् शक्त्या जपित्वा तन्मन्त्रम् कर्तव्यम् व्यावहारिकम् ये त्वम् वरीशवद्भक्ता श्रुरिहात्मनिवेदिनः तैश्च मानसपूजान्तम् कार्यमुक्तक्रमेण वै शैली वा धातुजामूर्तिशालग्रामूर्त्येव तैः द्रव्यैर्यथार्थैः कृष्णस्य जप्योऽथाष्टाक्षरो मनुः स्तोत्रादेरथ कृष्णस्य पाठः कार्यस्वशक्तितः तथा न धीतगिर्वाणैः कार्यम् तन्नाम कीर्तनम् हरेर्विधाय नैवेद्यम् भोज्यम् प्राशादिकम् ततः कृष्णसेवा परे प्रीत्या भवितव्यम् च तैः सदा
प्रोक्तास्ते निर्गुणा भक्ता निर्गुणस्य हरेर्यतः सम्बन्धा तत्क्रियाकारवा भवन्त्येव हि निर्गुणाः भक्तैरेतैस्तु कृष्णायानर्पितम् वार्यपि क्वचित् नवेयम् नैव भक्ष्यम् च पत्रकन्दफलाद्यपि सर्वैरशक्तौ वार्धक्याद्गरीयस्यापदाथवा भक्ताय कृष्णमन्यस्मै दत्त्वा वृत्त्यम् यथा बलम् आचार्येणैव दत्तम् यदश्च तेन प्रतिष्ठितम् कृष्णस्वरूपम् तत्सेवम् वन्दमेवेतरत्तु यत् भगवन्मन्दिरम् सर्वैः सायम् गन्तव्यमन्वहम् नाम सङ्कीर्तनम् कार्यम् तत्रौच्चैराधिकापतेः कार्यास्तस्य कथावार्ता श्रव्याश्च परमादरात् वादित्रसहितम् कार्यम् कृष्णकीर्तनमुत्सवे प्रत्यहम् कार्यमित्थम् हि सर्वैरपि मदाश्रितैः संस्कृतप्राकृतग्रन्थाभ्यासश्चापि यथामति यादृशैर्यो गुणैर्युक्तस्तादृशे स तु कर्मणि योजनीया विचार्यैव नान्यथा तु कदाचन अन्नवस्त्रादिभिः सर्वैः स्वकीयाः परिचारकाः सम्भावनीयाः सततम् यथा योग्यम् यथा धनम् यद्रगुणो यः पुरुषस्तादृशा वचनेन सह देशकालानुसारेण भाषणीयो न चान्यथा गुरुभूपालवर्षिष्ठस्यागि विद्वत्तपस्विनाम् अभ्युत्थानादिना कार्यः सन्मानो विनयन्वितैः नौरो कृत्वा पादमेकम् गुरुदेव नृपन्तिके उपवेश्यम् सभायाम् च जानू बद्ध्वा न वाससा विवादो नैव कर्तव्यः स्वाचार्येण सह क्वचित् पूज्योन्नधनवस्त्रादेर्यथा शक्ति स चाखिलैः समायान्तम् निशम्यासु प्रत्युद्गन्तव्यमादरात् तस्मिन् यात्तनुगम्यम् च ग्रामान्तावधिमत्श्रितैः अपि भूरिफलम् कर्म धर्मापेतम् भवेद्यदि आचर्यम् तर्हि तन्नैव धर्मः सर्वार्थदोस्तिः पूर्वैर्महद्भिरपि यत् अधर्माचरणम् क्वचित् कृतम् स्यात् तत्तु न ग्राह्यम् ग्राह्यो धर्मस्तु तत्कृतः गुह्यवार्तादु कस्यापि प्रकाश्यानैव कुत्रचित् समद्रष्ट्या न कार्यश्च यथाहार्चाव्यतिक्रमः विशेषनियमोद्धार्यश्चातुर्मास्येऽखिलैरपि एकस्मिन् श्रावणे मासि सत्त्वशक्तैस्तु मानवैः विष्णोः कथाया श्रवणम् वाचनम् गुणकीर्तनम् महापूजा मन्त्रजपस्तोत्रपाठप्रदक्षिणाः साष्टाङ्गप्रणतिश्चेति नियमायुत्तमामताः एतेष्वेकतमो भक्त्या धारणीयो विशेषतः एकादशीनाम् सर्वासाम् कर्तव्यम् व्रतमादरात् कृष्णजन्मदिनानाम् च शिवरात्रेत्सोत्सवम् उपवासदिने त्याज्या दिवा निद्रा प्रयत्नतः उपवासस्तया नैषेन्मैथुनेनैव यन्नृणाम् सर्ववैष्णवराजश्रीवल्लभाचार्यनन्दनः श्रीविठ्ठलेश कृतवान्यमृतोत्सवनिर्णयम् कार्यास्तमनुसृत्यैव सर्व एव व्रतोत्सवाः सेवारीतिश्च कृष्णस्य ग्राह्या तदुदितैव हि कर्तव्याद्वारिका मुख्यतीर्थयात्रा यथाविधि सर्वैरपि यथाशक्तिभाव्यम् दीनेषु वत्सलैः विष्णुः श्रियो गणपतिः पार्वती च दिवाकरः एता पूज्यतया मान्या देवता पञ्चमामकैः भूतादिपद्रवे क्वापि वर्म नारायणात्मकम् जप्यम् च हनुमन्मन्त्रो जप्यो न क्षुद्रदैवतः रवेरिन्दोश्चोपरागे जायमाने पराक्रियाः हित्वा सुसुतिभिः सर्वैः कार्यकृष्णमनुर्जपः जातायामथ तन्मुक्तौ कृत्वा स्नानम् सतैलकम् देयम् दानम् गृहिजनैः शक्यान्यैश्वर्यैश्वरः जन्मा शौचम् मृता शौचम् स्वसम्बन्धानुसारतः पालनीयम् यथा शास्त्रम् चातुर्वर्ण्यधनैर्मम
भाव्यम् समदमक्षान्ति सन्तोषादिगुणान्वितैः ब्राह्मणैः शौर्यधैर्यादिगुणोपेतैस्तबाहुजैः वैश्यैश्चक्षुषि वाणिज्यकुशीदमुखवृत्तिभिः भवितव्यम् तथा शूद्रैर्द्विजसेवादिवृत्तिभिः संस्काराश्चाह्लिकम् साद्धम् यथा कालम् यथा धनम् स्वस्वगृह्यानुसारेण कर्तव्यम् च द्विजन्मभिः अज्ञानाज्ञानतो वापि गुरुवालघुपातकम् क्वापि स्यात्तर्हिम् तत्प्रायश्चित्तम् कार्यम् स्वशक्तितः वेदाश्चव्याससूत्राणि श्रीमद्भागवताभिधम् पुराणम् भारते तु श्रीविष्णोर्नाम सहस्रकम् तथा श्रीभगवद्गीता नीतिश्च विदुरोदिता श्रीवासुदेवमाहात्म्यम् स्कान्दवैष्णवखण्डकम् धर्मशास्त्रान्तर्गता त्रयाग्नवल्क्यर्षै स्मृतिः एतान्यष्टममेष्टानि सच्छास्त्राणि भवन्ति स्वहितेच्छुभिरेतानि मच्छिष्यै सकलैरपि श्रोतव्यान्यथ पाठ्यानि कथनीयानि च द्विजैः तत्राचारव्यवहृति निष्कृतानाम् च निर्णये ग्राह्यामिताक्षरोपेता याज्ञवल्क्यस्य च स्मृतिः श्रीमद्भागवतस्यैषु स्कन्धो दशमपञ्चमौ सर्वाधिकतया ज्ञेयो कृष्णमाहात्म्यबुद्धये दशमपञ्चमस्कन्धो याज्ञवल्क्यस्य च स्मृतिः भक्तिशास्त्रम् योगशास्त्रम् धर्मशास्त्रम् क्रमेण मे शारीरकाणाम् भगवद्गीतायाश्चावगम्यताम् रामानुजाचार्यकृतम् भाष्यमाध्यात्मिकम् मम एतेषु यानि वाक्यानि श्रीकृष्णस्य वृषस्य च अत्युत्कर्षपराणि स्युस्तथा भक्तिविरागयोः मन्तव्यानि प्रधानानि तन्येवेतरवाक्यतः धर्मेण सहिता कृष्णभक्तिः कार्येति तद्रहः धर्मो ज्ञेयः सदाचारः श्रुतिस्मृत्युपपादितः महात्म्यज्ञानयुग्भूरि स्नेहो भक्तिश्च माधवे वैराग्यम् ज्ञेयमप्रीति श्रीकृष्णेतरवस्तुषु ज्ञानम् च जीवमाये स्वरूपाणाम् सुष्ठु वेदनम् हृत्स्थाणुसूक्ष्मश्चिद्रूपो ज्ञाता व्याप्याखिलम् तनुम् ज्ञानशक्त्या स्थितो जीवो ज्ञेयोच्छेद्यादिलक्षणः त्रिगुणात्मातमः कृष्णशक्तिर्देहतदीययोः जीवस्य चाहम् ममता हेतुर्मायावगम्यताम् हृदये जीववज्जीवेऽन्तर्यामितया स्थितः ज्ञेयः स्वतन्त्र ईशोऽसौ सर्वकर्मफलप्रदः स श्रीकृष्णः परम् ब्रह्म भगवान् पुरुषोत्तमः उपास्य इष्टदेवो नः सर्वाविर्भावकारणम् स राधया यतो ज्ञेयो राधाकृष्ण इति प्रभुः रुक्मिण्या रमयोपेतो लक्ष्मीनारायणः स हि ज्ञेयोऽर्जुनेन युक्तोऽसौ नरनारायणाभिधः बलभद्रादियोगेन तत्तन्नामोच्यते स च एते राधादयो भक्तास्तस्य स्युपार्श्वतः क्वचित्तदङ्गेति स्नेहात् स तु ज्ञेयस्तदैकलः अतश्चास्य स्वरूपेषु भेदो ज्ञेयो न सर्वथा चतुरादिभुजत्वम् तु द्विबाहोस्तस्य चैच्छिकम् तस्यैव सर्वथा भक्तिः कर्तव्यामनुजैर्भुवि निःश्रेयसकरम् किञ्चित् ततोऽन्यन्येति दृश्यताम् गुणान् गुणवत्ताय ज्ञेयम् ह्येतत्परम् फलम् कृष्णे भक्तिश्च सत्सङ्गोऽन्यथा यान्ति विदोऽप्यधः कृष्णस्तदवताराश्च ध्येयास्तत्प्रतिमापि च न तु जीवानुदेवाद्या भक्ता ब्रह्मविदोऽपि च निजात्मानम् ब्रह्मरूपम् देहत्रयविलक्षणम् विभाव्यते न कर्तव्या भक्तिः कृष्णस्य सर्वदा श्रव्य श्रीमद्भागवत दशमस्कन्धयादरात् प्रत्यहम् वा सकृद्वर्षैर्वर्षैवाच्योऽथ पण्डितैः कारणीया पुरश्चर्या पुण्यस्थानेश्च शक्तितः विष्णुनाम सहस्रादेश्चापि कार्यर्थितप्रदा
देव्यामापदि कष्टायाम् मानुष्याम् वा गदादिषु यथा स्वपररक्षा स्यात् तथा वृत्त्यम् न तन्यथा देशकालवयो वित्तजातिशक्त्यनुसारतः आचारो व्यवहारश्च निःस्कृतम् चारुधार्यताम् मतम् विशिष्टाद्वैतम् मे गोलोको धाम चर्चितम् तत्र ब्रह्मात्मना कृष्णसेवा मुक्तिश्च गम्यताम् एते साधारणा धर्मा पुंसाम् सैनाम् च सर्वतः मदाश्रितानाम् कथिता विशेषानथ कीर्तये मध्येष्ठावरदभ्रातुर्सुताभ्याम् तु कदाचन स्वासन्न सम्बन्धहीना नोपदेश्या हि योषितः न स्पृष्टव्यास्तथा क्वापि भाषणीयास्तथा न हि क्रौर्यम् कार्यम् न कस्मिंश्चिन्न्यासो रक्ष्यो न कस्यचित् प्रतिभूत्वम् न कस्यापि कार्यम् च व्यावहारिके भिक्षया पदतिक्रम्या न तु कार्यम् ऋणम् परित स्वशिष्यार्पितधन्यश्च कर्तव्यो विक्रयो न च जीर्णम् दत्त्वा नवीनम् तु ग्राह्यम् तन्ने स विक्रयः भाद्रशुक्लचतुर्थ्याम् च कार्यम् विघ्नेशपूजनम् ईशकृष्णचतुर्दश्याम् कार्यार्चा च हनूमतः मदाश्रितानाम् सर्वेषाम् धर्मरक्षणहेतवे गुरुत्वे स्थापिताभ्याम् च ताभ्याम् दीक्षा मुमुक्षवः यथाधिकारम् संस्थाप्य स्वे स्वे धर्मे निजास्तिकाः मान्याः सन्तश्च कर्तव्यः सच्छास्त्राभ्यासयादरात् मया प्रतिष्ठापितानाम् मन्दिरेषु महत्सु च लक्ष्मीनारायणादीनाम् सेवाकार्या यथाविधि भगवन्मन्दिरम् प्राप्तो यन्नार्थी कोऽपि मानवः आदरात् खलु सम्भाव्यो दानेनानश्च शक्तितः संस्थाप्य विप्रम् विद्वांसम् पाठशालाम् विधाप्य च प्रवर्तनीया सद्विद्या भुवि यत्सुकृतम् महत अथैतयोस्तु भार्याभ्यामाज्ञयापत्युरात्मनः कृष्णमन्त्रोपदेशश्च कर्तव्यः स्त्रीभ्येव हि शासन्न सम्बन्धहीना नरास्ताभ्याम् तु कर्हिजित न स्पृष्टव्या न भाष्याश्च तेभ्यो दर्शम् मुखम् न च गृहाख्याश्रमिणो येषु पुरुषा मदुपस्रुताः श्वासन्न सम्बन्धहीना न स्पृश्या विधवाश्च तैः मात्रा स्वस्त्रा दुहित्रा वा विजनेतु वयस्थया अनापदि न तैस्थेयम् कार्यम् दानम् न योषितः प्रसङ्गो व्यवहारेण यस्या केनापि भूपतेः भवेत् तस्या स्त्रिया कार्यप्रसङ्गो नैव सर्वथा अन्नाद्यै शक्तितोभ्यश्च अतिथिस्तेर्गुहागतः दैवम् पैत्रम् यथा शक्ति कर्तव्यम् च यथोचितम् यावज्जीवम् च शुश्रूषा कार्या मातुर्पितुर्गुरोः रोगार्तस्य मनस्यस्य यथा शक्ति च मामकैः यथा शक्युद्यमः कार्यो निजवर्णाश्रमोदितः मुष्मच्छेदो न कर्तव्यो वृषस्य कृषिवृत्तिभिः यथा शक्ति यथा कालम् सङ्ग्रहोन्न धनस्य तैः यावध्ययम् च कर्तव्यः पशुमद्भिस्तृणस्य च गवादीनाम् पशूनाम् च तृणतोयादिभिर्यदि सम्भावनम् भवेत्सेन रक्ष्यास्ते तर्हि नान्यथा ससाक्ष्यमन्तरालेखम् पुत्रमित्रादिनापि च भुवित्तदानादानाभ्याम् व्यवहारम् न कर्हिजित कार्ये वैवाहिके स्वस्य नरस्य वाक्यधनस्य तु भाषाबन्धो न कर्तव्यस्य साक्ष्यम् लेखमन्तरा आयद्रव्यानुसारेण व्ययः कार्यो हि सर्वदा अन्यथा तु महाद्दुःखम् भवेदित्यवधार्यताम् द्रव्यस्यायो भवेद्यावान् व्ययो भाव्यावहारिके तौ संस्मृत्य स्वयम् लेखो स्वक्षरे प्रतिवासरम् निजवृत्त्युद्यमप्राप्त धनधान्यादितस्तदैः अर्त्योदशम् सकृष्णाय विंशम् स्वस्तिह दुर्बलैः एकादश
एकादशीमुखानाम् च व्रतानाम् निजशक्तितः उद्यापनम् यथा शास्त्रम् कर्तव्यम् चिन्तितार्थदम् कर्तव्यम् कारणीयम् वा श्रावणे मासि सर्वथा बिल्वपत्रादिभिः प्रीत्या श्रीमहादेव पूजनम् स्वाचार्यान्नरुणग्राह्यम् श्रीकृष्णस्य च मन्दिरात् ताभ्याम् सव्यवहारार्थम् पात्रभुंसाम् शुकादि च श्रीकृष्णगुरुसाधूनाम् दर्शनार्थम् गतोपथि तत्स्थानेषु न तग्राह्यम् परान्नम् निजपुण्यहृतम् प्रतिज्ञातम् धनम् देयम् यस्यात् तत्कर्मकारिणे न गोप्यमृणशुद्ध्यादिव्यवहारम् न दुर्जनैः दुष्कालश्च रिपूणाम् वा नृपस्योपद्रवेण वा लब्ध्वा धनप्राणनाशप्राप्तः स्याद्यत्र सर्वथा मूलदेशोऽपि सस्येषाम् सद्य एव विचक्षणैः त्याज्योमलाश्रितैस्थेयम् गत्वा देशान्तरम् सुखम् आढ्यैस्तु गृहिणी कार्या अहिंसा वैष्णवामखाः तीर्थेषु पर्वसु तथा भोज्या विप्राश्च साधवः महोत्सवा भगवतः कर्तव्या मन्दिरेषु तैः देयानि पात्रविप्रेभ्यो दानानि विविधानि च मदाश्रितैर्मृगैर्धर्मशास्त्रमाश्रित्य चाखिलाः प्रजा स्वापुत्रवत्पाल्या धर्मस्थाप्यो धरातले राज्याङ्गोपाय संवर्गा ज्ञेयास्तीर्थानि चार्जसा व्यवहारविदः सद्भ्या दण्ड्याश्च लक्षणैः सभट्टकाभिर्नारीभिः सेव्यः स्वपतिरीशवत अन्धो रोगी दरिद्रो वा षण्ढो वाच्यम् न दुर्बलः रूपयौवनयुक्तस्य गुणिनोऽन्यरनश्च तु प्रसङ्गो नैव कर्तव्यस्ताभिः साहजिकोऽपि च नरेक्षणाभ्यूरुकुचा नित्तरीया च नो भवेत् साध्वी स्त्री न च भण्डेक्षा न निर्लज्जादिसङ्गिनी भूषा सदम् सुमधुतिः परगेहोपवेशनम् त्याज्यम् हास्यादिक स्त्रीभिः पत्यो देशान्तरम् गते विधवाभिस्तु योषाभिः सेव्यः पतिधिया हरिः आज्ञायाम् पितृपुत्रादैर्भृत्यम् स्वातन्त्र्यतो न तु स्वासन्न सम्बन्धहीना नरा स्पृश्या न कर्हिजित तरुणैश्चैश्च तारुण्यैः भाष्यम् नावश्यकम् विना स्तनन्धयस्य नुस्पर्शेन दोषोऽस्ति पशोरिव आवश्यके च वृद्धस्य स्पर्शे तेन च भाषणे विद्यानासन्न सम्बन्धात् ताभिः पाठ्या न कापि नुः व्रतोपवासै कर्तव्यो मुहुर्देहदमस्तथा धनम् च धर्मकार्येऽपि स्वनिर्वाहोपयोगि यत् देयम् ताभिर्न क्वापि देयम् चेदधिकम् तदा कार्यश्च सकृदाहारस्ताभिः सापस्तु भूतले मैथुनासक्तयोर्वीक्षा क्वापि कार्यानदेहिनोः वेषो न धार्यस्ताभिश्च सुवासिन्या स्त्रियस्तथा न्यासिन्या वीतरागाया विकृतश्च न गर्भिजित संगो न गर्भपातिन्या स्पर्शकार्यश्च योषितः शृङ्गारवर्ता नृणाम् कार्या श्रव्या न वैक्वजितम् निजसम्बन्धिभिरपि तारुण्यै तरुणै नरैः साकम् रहसि न स्थेयम् ताभिरापदमन्तरा न होलाखेलनम् कार्यम् न भूषादेश्च धारणम् न धातुसूत्रयुक्षुक्ष्मवस्त्रादेरपि कर्हिजित सधवा विधवाभिश्च न स्नातव्यम् निरम्बरम् स्वजोदर्शनम् स्त्रीभिर्गोपनीयम् न सर्वथा मनुष्यम् चांसुकादीनि नारी क्वापि रजस्वला दिनत्रयम् स्पृशेन्नैव स्नात्कातुर्ये निशा स्पृशेत् नैष्ठिकौ व्रतवन्तो ये वर्णिनो मधुपाश्रयाः ते स्पृश्या न स्त्रियो भाष्या न च वीक्षाश्च ताधिया तासाम् वार्ता न कर्तव्या न श्रव्याश्च कदाचन
तत्पादचारस्थानेषु न च स्नानादिकाक्रियाः देवताप्रतिमाम् हित्वा लेख्या काष्ठादिजापि वा न योषित् प्रतिमा स्पृश्य न वीक्षा बुद्धिपूर्वकम् न स्त्रीप्रतिकृतिकार्या न स्पृश्यम् योषितम् सुखम् न वीक्षम् मैथुन परम् प्राणिमात्रम् च तेर्धिया न स्पृश्यो नैक्षणीयस्य नारी वेषधरः पुमान् न कार्यम् स्त्रीसमुद्दिश्य भगवद्गुणकीर्तनम् ब्रह्मचर्यव्रतत्यागपरम् वाक्यम् गुरोरपि तैर्न मान्यम् सदास्थेयम् धीरैस्तुष्टैरमानिभिः स्वातिनैकट्यमायान्ति प्रसभम् वनिता तुया निवारणीया सा भास्य तिरस्कृत्यापि वाद्धृतम् प्राणापद्युपपन्नायाम् स्त्रीणाम् स्वेषाम् च वाक्वदिता तदा स्पृष्टापि तद्रक्षा कार्या सम्भाष्यताश्च वा तैलाभ्यङ्गो न कर्तव्यो न धार्यम् चायुधम् तथा लेशो न विकृतो धार्यो जेतव्यारसना च तैः परिवेषणकर्त्री स्याद्यत्र स्त्रीविप्रवेश्मने न गम्यम् तत्र भिक्षार्थम् गन्तव्यमितरत्र तु अभ्यासो वेदशास्त्राणाम् कार्यश्च गुरुसेवनम् वर्ज्यस्त्रीणामि वस्त्रेण पुंसाम् सङ्गस्ततैः सदा चर्मवारिन वैपेयम् जात्या विप्रेण केनचित् फलाण्डुलशुनाद्यम् च तेन भक्ष्यम् न सर्वथा स्नानम् सन्ध्याम् च गायत्री जपम् श्रीविष्णुपूजनम् अकृत्वा वैश्वदेयम् च कर्तव्यम् नैव भोजनम् साधवो यथ ते सर्वे नैष्टिकब्रह्मचारिवत स्त्रीस्त्रेण सङ्गादिवर्ज्यम् जेतव्यास्तन्दरादयः सर्वेन्द्रियाणि जेयानि रसनातु विशेषतः न द्रव्यसङ्ग्रहः कार्यः कारणीयो न केनचित् न्यासो रक्षो न कस्यापि धैर्यम् त्याज्यम् न कर्हिचित् न प्रवेशयितव्यातः स्वावासे स्त्री कदाचन निरसङ्घविना रात्रौ चलितव्यमनापदी एकाकिभिर्न गन्तव्यम् तथा क्वापि विनापदम् अनर्ध्यम् चित्रितम् वासः कुसुम्भाद्यैश्च रञ्जितम् न धार्यम् च महावस्त्रम् प्राप्तमन्यस्थयापि तत् दीक्षाम् सभाविना नैव गन्तव्यम् गृहिणो गृहम् व्यर्थः कालो न नेतव्यो भक्तिम् भगवतो विना पुमानेव भवेद्यत्र पक्वान्न परिवेषणः ईक्षणादि भवेन्नैव यत्र स्त्रीणाम् च सर्वथा तत्र गृहि गृहे भोक्तुम् गन्तव्यम् साधुभिर्मम अन्यथा मानमर्थित्वा पाकः कायम् स्वयम् ततैः आर्षभो भरतत्पूर्वम् जडविप्रो यथा भुवि अवर्ततात्र परमहंसे वृत्त्यम् तथैव तैः वर्णिभिः साधुभिश्चैकै वर्जनीयम् प्रयत्नतः ताम्बूलस्य हि फेनस्य तमालादेश्च भक्षणम् संस्कारेषु न भोक्तव्यम् गर्भाधानमुखे सुतैः प्रेतश्राद्धेषु सर्वेषु श्राद्धे च द्वादशाहिके दिवाश्रापो न कर्तव्यो रोगाद्यापदमन्तरा ग्राम्यवार्तानकार्या च न श्रव्या बुद्धिपूर्वकम् स्वप्यम् न नैश्च खट्वायाम् विना रोगादिमापदम् निश्चद्मवर्तितव्यम् च साधूनामग्रतः सदा गालिदानम् ताडनम् च कृतम् कुमतिभिर्जनैः क्षन्तव्यमेव सर्वेषाम् चिन्तनीयम् हितम् च तैः दूतकर्म न कर्तव्यम् पैशुनम् चारकर्म च देहे हन्ता च ममता घकार्याम् वदनादिषु इति संक्षेपतो धर्मा सर्वेषाम् लिखिता मया साम्प्रदायिकग्रन्थेभ्यो ज्ञेय येषाम् तु विस्तरः सच्छास्त्राणाम् समुद्धृत्य सर्वेषाम् सारमात्मना पत्रीयम् लिखिता नृणामभीष्टफलदायिनी इमामेव ततो नित्यमनुसृत्य मम श्रितैः यतात्मभिर्वर्तितव्यम् न तु स्वैरम् कदाचन
वर्तिष्यन्ते य इत्थम् विपुरुषायोषितस्तथा ते धर्मादिचतुर्वर्गसिद्धिम् प्राप्स्यन्ति निश्चितम् नेत्थम् याचरिष्यन्ति ते त्वस्मत्सम्प्रदायतः बहिर्भूता इति ज्ञेयम् स्त्रीपुंसैः साम्प्रदायिकैः शिक्षापत्या प्रतिदिनम् पाठोष्यामदुपाश्रितैः कर्तव्यो नक्षरग्नेस्तु श्रावणम् कार्यमादरात् वक्रभावे तु पूज्यैव कार्यास्या प्रतिवासरम् मद्रूपमिति मद्वाणी मान्येयम् परमादरात् युक्ताय सम्पदा देव्या दातव्येयम् तु पत्रिका आसुर्या सम्पदाढ्याय पुंसेन्देयानकर्हिदित विक्रमार्कशकश्चाब्दे नेत्राष्टवसु भूमिते वसन्ताद्यदिने शिक्षा पत्रीयम् लिखिता शुभा बीजाश्रितानाम् सकलार्तिहन्ता सधर्म भक्तेरवनम् विधाता दाता सुखानाम् मनसेप्सितानाम् तनोतु कृष्णाखिलमङ्गलम् नः।